सुसत्त्वनीचोच्चभावमुखनक्रगणैः समेता दुर्वाद्यजापतिगिलैर्गुरुराघवेन्द्रवाग्देवता सरिदमो विमलीकरोतु। श्रीराघवेन्द्रः सकलप्रदाता स्वपादकञ्जभज भक्तिबद्भ्यः अघाद्रिसम्भेदनदृष्टिवज्रः क्षमा सुरेन्द्रोऽवतु माम् सदायम्। श्रीराघवेन्द्रो हरिपादकञ्जनिषेवणाल्लब्धसमस्तसम्पत् देवस्वभावो दिविजद्रुमोऽयमिष्टप्रदो मे सततम् स भूयात्। भव्यस्वरूपो भवदुःखतूलसङ्घाग्निचर्यः सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेशो दुरत्यजोपप्लवसिन्धुसेतुः। निरस्तदोषो निरवद्यवेषः प्रत्यर्थिमूकत्वनिदानभाषः विद्वत्परिज्ञेयमहाविशेषो वाग्वैखरी निर्जितभव्यशेषः। सन्तानसम्पत्परिशुद्धभक्तिविज्ञानवाग्देहसुपाटवादीन् दत्त्वा शरीरोत्थसमस्तदोषान् हत्वा स नो व्याद्गुरुराघवेन्द्रः। यत्पादोदकसञ्चयः सुरनदी मुख्यापगासादिता सङ्ख्यानुत्तमपुण्यसङ्घविलसत्प्रख्यातपुण्यावहः। दुस्तापत्रयनाशनो भुवि महावन्ध्यासु पुत्रप्रदो व्यङ्गस्वङ्गसमृद्धितो ग्रहमहापापापहस्तं श्रये। यत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुपायितमानसाये यत्पादपद्मपरिकीर्तनजीर्णवाचस्तद्दर्शनम् दुरितकाननदावभूतम्। सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमध्वमदवर्धनः विजयीन्द्रकराब्जोत्थसुधीन्द्रवरपुत्रकः। श्रीराघवेन्द्रो यतिराड्गुरुर्मे स्याद्भजापहः ज्ञानभक्तिसुपुत्रायुर्यशः श्रीपुण्यवर्धनः। प्रतिवादिजगस्वान्तभेदचिह्नादरो गुरुः सर्वविद्याप्रवीणोऽन्यो राघवेन्द्रान्न विद्यते। अपरोक्षीकृतः श्रीशः समुपेक्षितभावजः अपेक्षितप्रदातान्यो राघवेन्द्रान्न विद्यते। दजादाक्षिण्यवैराग्यवाक्पाटवमुखाङ्कितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते। अज्ञानविस्मृतिभ्रान्तिसंशयापस्मृतिक्षयाः तन्द्राकम्पवचः कौण्ठ्यमुखाये चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः। ॐ श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः जपिताद्भावितान्नित्यमिष्टार्थाः स्युर्न संशयः। हन्तु नः कायजान् दोषानात्मात्मीयसमुद्भवान् सर्वानपि पुमर्थांश्च ददातु गुरुरात्मवित्। इति कालत्रये नित्यम् प्रार्थना यः करोति सः इहामुत्राप्त सर्वेष्टो मोदते नात्र संशयः। अगम्य महिमा लोके राघवेन्द्रो महायशाः। श्रीमध्वमददुग्धाब्धिचन्द्रोऽवतु सदा नघः। सर्वयात्राफलावाप्त्यै यथाशक्तिप्रदक्षिणम् करोमि तव सिद्धस्य बृन्दावनगतम् जलम्। शिरसा धारयाम्यद्य सर्वतीर्थफलाप्तये। सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम्। तव सङ्कीर्तनम् वेदशास्त्रार्थज्ञानसिद्धये। संसारे क्षयसागरे प्रकृतितो गाधे सदा दुस्तरे। सर्वावद्यजलग्रहैरनुपमैः कामादिभङ्गाकुले। नानाविभ्रमदुर्भ्रमे मितभयस्तोमादिफेनोत्कटे। दुःखोत्कृष्टविषे समुद्धर गुरो मामग्नरूपम् सदा। राघवेन्द्र गुरुस्तोत्रम् यः पठेद्भक्तिपूर्वकम् तस्य कुष्ठादिरोगाणाम् निवृत्तिस्त्वरया भवेत्। अन्धोऽपि दिव्यदृष्टिः स्यादेडमूकोऽपि वाक्पतिः। पूर्णायुः पूर्णसम्पत्तिस्तोत्रस्यास्य जपाद्भवेत्। यः पिबेज्जलमेतेन स्तोत्रेणैवाभिमन्त्रितम् तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात्। यद्वृन्दावनवासाद्य पङ्गुः खञ्जोऽपि वा जनः स्तोत्रेणानेन यः कुर्यात् प्रदक्षिणनमस्कृति। स जङ्घालो भवेदेव गुरुराजप्रसादतः। सोमसूर्योपरागे च पुष्यार्कादिसमागमे। योऽनुत्तममिदम् स्तोत्रमष्टोत्तरशतम् जपेत्। भूतप्रेतपिशाचादिपीडा तस्य न जायते। एतत् स्तोत्रम् समुच्चार्य गुरोर्बृन्दावनान्तिके। दीपसंयोजनाज्ञानम् पुत्रलाभो भवेद्ध्रुवम्। परवादिजयो दिव्यज्ञानभक्त्यादिवर्धनम्। सर्वाभीष्टप्रवृद्धिः स्यान्नात्र कार्या विचारणा। राजचोरमहाव्याघ्रसर्पनक्रादिपीडनम् न जायतेऽस्य स्तोत्रस्य प्रभावान्नात्र संशयः। यो भक्त्या गुरुराघवेन्द्रचरणद्वन्द्वम् स्मरन् यः पठेत् स्तोत्रम् दिव्यमिदम् सदा न हि भवेत् तस्य सुखम् किञ्चन। किन्त्विष्टार्थसमृद्धिरेव कमलानाथ प्रसादोदयात्। कीर्तिर्दिग्विदिता विभूतिरतुला साक्षी हयास्योऽत्र हि। इति श्रीराघवेन्द्रार्य गुरुराजप्रसादतः कृतम् स्तोत्रमिदम् पुण्यम् श्रीमद्भिर्ह्यपणाभिधैः। पूज्याय राघवेन्द्राय सत्यधर्मरताय।